अथ दशमहाविद्यास्तोत्रम्। ॐ श्री गणेशाय नमः। ॐ नमस्ते चण्डिके चण्डिचण्डमुण्डविनाशिनी। नमस्ते कालिका कालमहाभयविनाशिनी। शिवे रक्ष जगद्धात्रि प्रसीद हरवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालां विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गौरप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्धविद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनिसिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गां दुर्गार्तिनाशिनीम् उग्रामुग्रमयीमुग्रतारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं। विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरोराद्यामाद्यानाथप्रपूजितां श्रीं दुर्गां धनदामन्नपूर्णां पद्मां सुरेश्वरीं। प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालामबलागणभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्वशिवागणविभूषितां नारायणीं विष्णुभोज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यामनित्यां गुणवर्जितां सगुणां निर्गुणां ध्येयामर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां। प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं। चतुर्भुजां दशभुजामष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथप्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहासप्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं। प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये। इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। ॐ इति दशमहाविद्यास्तोत्रं सम्पूर्णम्।